ओम ध्रुवंते राजापरणो ध्रुवंते वो बृहस्पते ध्रुवंते राष्ट्रंधारयताम् ओम मधुवातार्दायिरे मधुक्षरन्दुरिन्दवः माध्वेन सन्तोषधीः मधुनक्तमुदोषसि मधुमत्सार्घ्यं मृजः मधुद्यौरस्ननः पिता मधुमानुनो वनस्पतिर्मधुमागुमस्तु सूर्यः मार्गेर्गावो भवन्तु नः स्वादुपवस्वदिव्याय जन्मने स्वादरिन्द्राय सुहवे तुनाम्ने स्वादरमित्राय वरुणाय वायुवे बृहस्पतये मधुमागुमधाभ्यः అక్కడ వచ్చి కూడా తీసుకున్నాను రెండు సంవత్సరాలు అట్లనే ఉండేది మనం చూసుకునే పని వాళ్ళే వస్తారు అనుభవాలు మన పోషానికి ఇవ్వాలి
यजमार्याः हरिनामदेवत्याः यजमानस्य सह कुटुम्बानां यजमानस्य पितुः वडबालगोत्रोद्भवस्य रामचन्द्रारेड्डी नामधेयस्य सह कुटुम्बस्य श्री विश्वावसु नाम संवत्सरे पुनः राज्याधिकार सिद्धिरस्तु पूर्ण आयुरारोग्य